दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं संकल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः समित्कुशप्रसूनानि कन्धमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने। स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरं। यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवताद्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। श्री दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे। धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं। सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं। दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच। देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच। किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच। गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः समित्कुशप्रसूनानि कन्धमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरं यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत्स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप्छन्दः श्रीदत्तात्रेयो देवताद्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। श्री दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे। धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं। सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं। दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं। मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर। मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः। तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै। इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः। करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम्। अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः। समित्कुशप्रसूनानि कन्धमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति। तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे। कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुं। तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने। स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम्। यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवता। द्रां बीजं आं शक्तिः क्रौं कीलकं ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्री दत्तात्रेय प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। श्री दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम्। अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः। समित्कुशप्रसूनानि कन्धमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति। तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे। कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुं। तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः। सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने। स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम्। यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवताद्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। श्री दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः। स प्रसूनानि कन्धमूलफलादिकम्। प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति। तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे। कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुम्। तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः। सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने। स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम्। यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिम्। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवताद्रां बीजम् आं शक्तिः क्रौं कीलकम्। ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। दत्तात्रेय वज्रकवच स्तोत्रम्। ऋषय ऊचुः कथं सङ्कल्पसिद्धिः स्याद्वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशाः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकायसमायुतम् अप्रयत्नमनायासमखिन्नं सुखमास्थितम्। पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायतः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः सततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमधार्मिकाः समित्कुशप्रसूनानि कन्धमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनाः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयः स्मर्तृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तं। मयोपहूतमहाभाग। भवतः सम्प्राप्तो दत्तात्रेय महामुने। स्मतृगामी त्वमित्येतत् किं वदन्ति परीक्षितुम्। मयाद्या संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी। अभ्यक्त्या वा सुभक्त्या वा यः स्मरेन्नामनन्यधीः। तदानीं तमुपागम्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम्। यदिष्टं तद्वृणीष्वत्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते। त्वच्चिते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गवा। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येत्यवदन्मुनिं। तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं। न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमहामन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवताद्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः। ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः।